मित्राणि सादरं नमस्ते। तत्र भवतां श्रोतृजनानां करुणोत्सवां संस्कृत प्रसारण शोभन सुकृत्य निरतां गगनगामिनीं संस्कृत साप्ताहिकीम् आदाय समुपस्थितोऽस्ति अयं स्वस्तिवाचको युवराज भट्टराई। विदन्ति भवन्तः यत् सम्प्रति कोरोना नाम्नीं महामारीं विरुध्य समग्रमपि राष्ट्रम् एकीभूय युध्यति। तर्हि आयान्तु सर्वादौ सुरक्षा सङ्कल्पं कुर्मः। मुखावरकं सन्धारयन्तु, सामाजिकदौर्यं परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। प्रिय श्रोतारः, अयमस्ति जलदागमनस्य वर्षा ऋतोः पावनकालः। भूतभावन भगवतः शङ्करस्य उपासनायै सर्वोत्तमः समयः श्रावणमासः। केनापि कविना सत्यमेव प्रोक्तं वर्षा ऋतुविषये। वहन्ति वर्षन्ति नदन्ति भान्ति ध्यायन्ति नित्यन्ति शुनिश्वसन्ति नद्यां घनामत्त गजाः वनन्ता फुल्लप्रसूनाः शिखिनः प्लवंगा। तर्हि आयान्तु वर्षा ऋतुविषयक सुमधुर सुभाषितस्य श्रवणाय। सुभाषितं च प्रस्तौति अस्माकं सहयोगिनी लता वसिष्ठः। नवमासधृतं गर्भं भास्करस्य गभस्तिभिः पीत्वा रसं समुद्राणां द्यौः प्रसूते रसायनम्। वाल्मीकि रामायण के इस श्लोक में वर्षा को जीवन का पारसमणि कहा है। अर्थ है 9 महीने तक आसमान ने सूर्य किरणों के माध्यम से समुद्रों का पानी पिया है और अब वे वर्षा बूंदों को जन्म दे रहे हैं। श्रुतम् अस्माभिः प्रसाद गुणवत् सुभाषितं निश्चप्रचं सुभाषितोक्तं सत्यमेव। विदन्ति भवन्तः सर्वोऽपि लोकः त्रिविध दुःखस्य निवारणाय विविधान् उपायान् आचरति। तत्रापि भारतीय समाजे दुःख निवारणाय आवेदात् लौकिक वैदिक वाङ्मयेषु शिवभक्तेः महत्त्वम् अस्ति प्रकीर्तितं मनीषिभिः ऋषिभिः महर्षिभिश्च। आगच्छन्तु तादृशमेव नरेन्द्र दत्त सेमवाल प्रस्तुतं शिवभक्ति भरितं प्रसंगं कर्णगोचरी कुर्मस्तावत्। नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय। नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय। नमः शिवाय नमः शिवाय नमः शिवाय ॐ नमः शिवाय नमः शिवाय नमः शिवाय नमः शिवाय ॐ नमः शिवाय। मन्दाकिनी सलिलचन्दन चर्चिताय नन्दीश्वर प्रमथनाथ महेश्वराय मन्दार पुष्प बहुपुष्प सुपूजिताय तस्मै मकाराय नमः शिवाय। नमः शिवाय नमः शिवाय नमः शिवाय ॐ नमः शिवाय। नमः शिवाय नमः शिवाय नमः शिवाय ॐ नमः शिवाय। अतीव रम्यः विविधासु उपासना पद्धतिषु रममाणः भारतीय समाजः आत्मकल्याणाय अनादिकालतः भक्तिमार्गम् अवलम्बते। अये संस्कृतैक सर्वस्वाः प्रेयांसः राष्ट्रस्य विश्वस्य च सर्वविध प्रत्यग्र क्रियाकलापानां सूचनार्थं वार्तानां वर्तते विशिष्टा भूमिका। तर्हि सम्प्रति प्रस्तूयन्ते प्रमुख वैश्विक घटनानां वार्ताः अस्मत् सहयोगिन्या सुषमा कुमार्या।
प्रधानमन्त्रिणा राष्ट्रिय शिक्षा नीत्याः प्रथम्यां वार्षिक्यां शिक्षा जगति सम्बोधितं। केन्द्रेण चिकित्सा दन्तचिकित्सा पाठ्यक्रमे अन्यपश्चवर्ति वर्गाय आर्थिक दृष्ट्या न्यूनवर्गाय च कृते आरक्षणम् उद्घोषितम्। संसदः सदनयोः द्वयोः कार्यजातं पेगासस् अन्य प्रकरणाञ्चालक्ष्य स्थगितम्। विदेशमन्त्रिणा डॉ एस जयशंकरेणोक्तं यत् अफगानिस्तानस्य समाधानं सैन्यप्रयोगेण नैव साधयिष्यति। रक्षामन्त्रिणा राजनाथसिंहेन ताजिकिस्तानदेशे अध्ययनरतेभ्यः भारतीय छात्रेभ्यः साकं सम्भाषणं व्यदधात्। बांग्लादेशे कॉक्स आपणे जलपूर भूस्खलनाच्च 11 जनाः मृत्युमुपगताः। अलास्का प्रायद्वीपे 8.2 इति रिएक्टर मापिका तीव्रतायुतं भूकम्पः अनुभूतः। केन्द्रप्रशासनं कोविड-19 एकं 6 सदस्यीय दलं केरलराज्यं प्रति प्रेषितम्। गृहसचिवेन अजय भल्लावर्येण असम मिजोरम राज्ययोः मुख्य सचिवैः साकम् आरक्षि महानिदेशकैः साकं च उपवेशनम् एकं साधितम्। संसदीय प्राविट् सत्रं प्रारब्धम्। संस्कृत साप्ताहिकी श्रवण समाकर्षिताः श्रोतारः सम्प्रति प्रयायोस्ति समाजोत्थान निरतानां मनीषिणां साक्षात्कारस्य। अस्मिन् विशिष्टे साक्षात्कार सम्भाषणे समुपस्थितो वर्तते संस्कृति समुन्नायकः सर्वश्लाघ्यचरितः श्री लाल बहादुर शास्त्री संस्कृत विश्वविद्यालयस्य शैक्षणिक पीठस्य प्रमुखः साहित्य विभागस्य च वरिष्ठः आचार्यः प्रोफेसर भागीरथी नंद महाभागः। अमुना साकं साक्षात्कार मन्त्रणां कुरुते अस्माकं सहयोगी सुनील जोशी। श्रूयतां तावत्। सन्ति अद्य आकाशवाण्याम् अस्माकं विशिष्टातिथयः साहित्य अकादेमी पुरस्कारेण सम्मानिताः संस्कृत ओडिया भाषयोः कमनीय रमणीय काव्य सर्जकाः प्रख्याताः कवयः आधुनिक संस्कृत साहित्य ध्वज प्रसारकाश्च प्रोफेसर भागीरथी नन्दवर्याः। आचार्याः सादरं नमस्क्रियते स्वागती क्रियते च भवद्भ्यः मया संस्कृत साप्ताहिकी इति कार्यक्रमेऽस्मिन्। धन्यवादः। भवतां कार्यक्रमेऽस्मिन् आवाहनेन अहम् अत्यन्तम् उपकृतोऽस्मि। आचार्याः भवद्भिः विरचितस्य तस्मिन् दिने इत्याख्यस्य कथासङ्ग्रहस्य चर्चा एषु दिनेषु संस्कृत जगति बहुधा श्रूयते। अयं जनः श्रोतृगणश्च कौतूहलवशात् अस्य कथासङ्ग्रहस्य संक्षिप्तकथां ज्ञातुं सन्ति सन्नद्धाः। कोरोनाकाले गृहे आबद्धतया तिथिरेव तस्मिन्नेव दिने इति कथासङ्ग्रहस्य रचनायाः कारणम्। तदानीम् आत्मप्रसादनाय मया संवेदनाप्रवणा इयं रचना उररीकृता। इतः इदं स्पष्टं प्रतिभाति यत् संवेदना एव साहित्ये चित्तविगलनस्य तदाकाराकारिततायाः आनन्दोपलब्ध्यश्च प्रकृष्टोपायः। अतः मया स्वजीवने अतीते घटितानां घटनानां स्मृतिः कल्पनोपेततया तस्मिन् दिने इति 14 कथानां संग्रहे आम्रेडिता। सहृदयेभ्यः एताः रोचन्ते इति भवन्मुखात् निशम्य महान् मे परितोषः सञ्जायते। आशु कथासु मुख्यपात्राणि सन्ति माता, पिता, दरिद्रः शाकविक्रेता, छात्रः, पीडिता नारी, पथिकः, युध्यन् मृतः सैनिकः, मध्यमवयः मानवः, भ्रष्टः सन्यासी इत्यादयः। प्रत्येकं पात्रे तदनुगुणः अव्याजव्यवहारः, व्यवहारानुगुणा भाषा या अनायासं लोकबोधगम्यतां व्रजेत् तथा प्रयोक्तुं मयात्र प्रयासः कृतः। अद्भुतं मार्मिकं विलक्षणं च कथाप्रवाहः भवताम् अस्य काव्यस्य। आचार्याः भवन्तः सन्ति रससिद्धाः कवयः। भवद्भिः प्रसिद्धस्य ज्ञानपीठमूर्ति देवी पुरस्कार सभाजितस्य याज्ञसेनी नाम्नः उत्कलभाषा निबद्धस्य उपन्यासस्य संस्कृतानुवादः अपि कृतः वर्तते। तस्य संस्कृतानुवाद सम्पादनस्य यात्रा कथम् आसीत् कृपया अस्माभिः सह विनिमयी कुर्वन्तु भवन्तः। याज्ञसेनी अनुवादाय मम गुरुभिः मम शोधच्छात्र जीवने राधावल्लभ त्रिपाठिभिः अहं नैकधा प्रेरितः। परस्तात्
जीविकोपलब्धेः परं मया तत् कार्यम् आरब्धम्। तदनुवादकाले मया स्वसाहित्यिकः आत्मा तस्मै समर्पितः। मूललेखिका येन रूपेण यद्वस्तु प्रकाशयति तत् तेनैव रूपेण अनुवक्तुं मया यत्नः कृतः। प्रतिपदं मया तद्गत भावे अवगाहनं कृतम्। जनाः नैके तम् अनूदितं ग्रन्थं मूलग्रन्थः इति अभिप्रयन्ति। स्वयं मूलरचयित्री डॉक्टर प्रतिभा राय महोदयापि एतत् वक्ति। याज्ञसेनी कल्पना, परंपरा, वास्तवता, लोकोत्तर सौन्दर्यादीनां समन्वयः, कर्मज्ञान भक्तीनाम् अपूर्वः संयोगः, येन मूर्तिदेवी ज्ञानपीठ अमृतकीर्ति प्रभृति पुरस्काराः अर्जिताः। आचार्याः भवन्तः साम्प्रतं श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालये अध्यापयन्ति। शोधनिर्देशकरूपेण च छात्रान् निर्दिशन्ति। भवताम् अनुसारेण साम्प्रतं संस्कृते निगूढानां कीदृशानां शोधविषयाणाम् उद्घाटनं, प्रकाशनं, सम्पादनं च अस्ति आवश्यकम्। संस्कृते शोधेषु नावीन्यम् आवश्यकम्। संस्कृते विषयाभावात् शोधवस्तूनाम् इष्टपेषणं भवति इति केचन मुधैव प्रलपन्ति। वस्तुतः शोधेषु नवीनार्थोद्घाटनमेव स्यात्। मानार्थं कालिदासादि कवीनां काव्यानि यावद्वारं वयं पठामः तावन्तः एव नवीनार्थाः समुद्भासन्ते। पठितुं नवीनास्फूर्तिः जागर्ति। इदं हि साहित्यलक्षणम्। एतादृशं नवाविष्कारस्य कार्यं करणीयम्। किञ्च संस्कृतं सर्वभाषा सर्वज्ञानजननी इति जनाः वदन्ति। तस्य प्रमाणम् अस्माभिः प्रदर्शनीयम्। मानार्थं यथा इदानीं मदधीने कश्चन छात्रः 21 शतके प्रमुख पारम्परिक हिन्दी चलच्चित्रेषु संस्कृतनाट्यशास्त्रीयः प्रभावः इति विषयम् आसाद्य कार्यं करोति। नचिरादेव शोधप्रबन्धः तस्य समर्पयिष्यते। नवीनानि कार्याणि स्युः इति मे पक्षः। आचार्याः ज्ञानानुसन्धानाभिवर्धन पुरस्सरं भवतां वाण्या वयं जाताः कृतकृत्याः। अस्माकं कृते स्वकीयानुपमसमयप्रदानाय वयं भवद्भ्यः धन्यवादान् प्रकटयामः। नमो नमस्ते। धन्यवादः। पुनर्मिलामः। श्रुतं सर्वैः संस्कृतवाङ्मयसमेधनपरं सर्वसमाजप्रेरकं वैदुष्यपूर्णं साक्षात्कार सम्भाषणम्। अये मित्राणि, सम्प्रति चलामस्तावत् संस्कृत दिग्दर्शिनी प्रभागं प्रति, यत्र संस्कृतभाषायाः गौरवख्यापकानां प्रचारपराणां च कार्यक्रमाणाम् उदन्तं प्रस्तौति अस्माकं सहयोगी पुरुषोत्तमः शर्मा। शृण्वन्तु तावत्। विगते भौमवासरे जुलाई 27 जामिया मिल्लिया इस्लामिया विश्वविद्यालये संस्कृतभारत्याः संयुक्ततत्त्वावधाने समायोजितायाः निःशुल्कं 10 दिवसीय अन्तर्जाल संस्कृत सम्भाषण कार्यशालायाः सम्पूर्तिसमारोहः आयोजितः। अस्यां कार्यशालायां विविधराज्येभ्यः प्रतिभागिनः समुपस्थिताः आसन्। पृथक् पृथक् दिनेषु होराद्वयम् अवधिकाले प्रसिद्धसंस्कृतविद्वद्भिः कार्यशाला सम्बोधिता। पश्चिमबंगाले स्थितस्य योगदा सत्संग पालमरा महाविद्यालये संस्कृतविभागस्य अथ च लोकभाषा प्रचारसमित्याः संयुक्ततत्त्वावधाने 20 दिवसीया संस्कृतसम्भाषण कार्यशाला समायोजिता। अस्याः कार्यशालायाः सम्पूर्तिसत्रं जुलाई 27 समायोजितम्। उत्तरप्रदेश संस्कृत संस्थानेन संस्कृतभाषा प्रशिक्षणाय आन्तर्जालीया कक्षा समायोज्यते। अस्यां कक्षायां सहभागितायै 8,500 जनैः पञ्जीकरणं कारितम्। श्रोतोभिः सूचितं यत् संस्कृतसम्भाषणाय जनैः रुचिपूर्णतया पञ्जीकरणं विधीयते। अये सुधीयः श्रोतारः, हिन्द्यादि भारतीय भाषा साहित्य प्रभावेण पाश्चात्य साहित्य संसर्गेण च संस्कृतमपि नैजं नवीनं रूपं धारयति। एतादृश्येव हिन्दीतः अनुदिता बालकविता प्रस्तौति अस्माकं सहयोगिनी साधना शर्मा बालमनोवल्लरी प्रभागे। श्रूयतां तावत्। बालः अद्य अहम् एकां कवितां श्रावयामि। कवितायाः शीर्षकः अस्ति जलं वर्षति छम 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 छम। जलं वर्षति
छम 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 जलं वर्षति छम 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 नीत्वा छत्रं यामो वयम् पादः स्खलितः पतिताहम् निम्नं छत्रम् ऊर्ध्वमहम् छम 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 जलं वर्षति छम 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 नीत्वा छत्रं यामो वयम् पादः स्खलितः पतिताहम् निम्नं छत्रम् ऊर्ध्वमहम् छम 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 छम। प्रियमित्राणि, अहो मनोहारिणा मुना गीतेन मन्ये भवन्तोऽपि स्वल्पवयस्काः सुकुमारबालकाः इव सन्ति सम्मोहिताः। अस्तु तर्हि सम्प्रति समुदं चलामः एकं भारतं श्रेष्ठं भारतम् इति प्रभागं प्रति, यत्र अस्माकं चिरपरिचिता वेतालमुदिता संस्कृतगौरवख्यापकं संस्कृताश्रितं बंगाली हिन्दी भाषीयानुवाद शिक्षणं कारयति। प्रथमं वाक्यमस्ति त्रिवर्णध्वजः भारतस्य राष्ट्रीय ध्वजः अस्ति। पहला वाक्य है भारत का राष्ट्रीय ध्वज तिरंगा झंडा है। बंगाली में भारतेर जातीय पताका तिरंगा पताका। द्वितीयं वाक्यमस्ति राष्ट्रीय ध्वजस्य मध्ये नीलवर्णस्य चक्रः अस्ति। दूसरा वाक्य है राष्ट्रीय ध्वज के बीच में नीले रंग का चक्र है। बंगाली में जातीय पताकार माझखाने एकटी नील वृत्त रयेछे। तृतीयं वाक्यमस्ति ध्वज मध्ये चक्रे 24 अराः सन्ति। तीसरा वाक्य है ध्वज के मध्य में स्थित चक्र में 24 तीलियां हैं। बंगाली में जातीय पताकार माझखाने अवस्थित चक्रे 24 मुखपात्र रयेछे। चतुर्थं वाक्यमस्ति एते अराः अहोरात्रं परिश्रमस्य परिचायकाः सन्ति। चौथा वाक्य है यह तीलियां अहर्निश परिश्रम करने का परिचायक हैं। बंगाली में एई मुखपात्र किंबा अहर्निश दिन रात्र परिश्रमेर लक्षण। पंचमं वाक्यमस्ति देशे राष्ट्रीय उत्सवेषु त्रिवर्णध्वजस्य ससम्मानम् उत्तोलनं भवति। पांचवा वाक्य है पूरे देश में राष्ट्रीय उत्सवों पर तिरंगा झंडा फहराया जाता है। बंगाली में सारा देशे जातीय उत्सवे तिरंगा पताका उत्तोलन करा होय। धन्यवादाः। अनुवादविधा संस्कृतप्रसारणस्य नूतनविधासु परिगण्यते, येन तस्याश्रयः सर्वासां भारतीयभाषाणाम् अनुवादपुरस्सरम् अस्माभिः विधीयते। संस्कृतभाषा एव भारतीयभाषाणां जीवातुभूता वर्तते। प्रिय संस्कृत साप्ताहिकी श्रोतारः, मन्ये अधुना भवन्तः समुत्सहन्ते साप्ताहिक ऐतिह्य घटनानां श्रवणाय। अहमपि तदर्थमेवास्मि समुद्यतः। ध्यानेन शृण्वन्तु तर्हि। जुलाई 19 ज्ञानपीठ पुरस्कार भाजनीभूतस्य तेलुगु भाषायाः प्रख्यातस्य कवेः सी नारायण रेड्डी वर्यस्य जन्मदिवसो वर्तते। जुलाई 19 प्रसिद्धः समाज परिष्कारस्य शिक्षाशास्त्रिणः स्वाधीनता सेनानिनश्च ईश्वरचन्द्र विद्यासागरस्य निधनं जातमासीत्। जुलाई 30 भारतस्य प्रसिद्ध महिला चिकित्सकायाः समाजसेविकायाश्च पद्मभूषण भूषितायाः मुत्तु लक्ष्मी रेड्डी वर्यायाः जन्मदिवसो वर्तते। प्रेष्ठाः श्रोतारः, समयः सम्प्रति मां भवद्भ्यो वियोजयति, अतएव गच्छामि। कृपया अनुज्ञापयन्तु मां गमनाय। आगामी शनि रविवासरयोः अस्मिन्नेव समये FM गोल्ड समाचार वाहिन्यां पुनः भवतां पुरतः विशिष्ट कार्यक्रमेण सार्धं समुपस्थास्यामः। तावत्पर्यन्तं भवन्तः आकाशवाण्या साकं संयुक्ताः तिष्ठन्तु। प्रिय श्रोतारः, भवन्तः कार्यक्रमविषये निजानुभवान्, परामर्शान्, प्रतिक्रियाः च ईमेल माध्यमेन अस्मान् प्रेषयितुम् अर्हिष्यन्ति। अस्माकं ईमेल सङ्केतोऽस्ति संस्कृतसाप्ताहिकी sanskritsaaptaahikee@gmail.com। नमो नमस्ते।